ஸ்ரீமன் நாராயணீயம் ஸ்ரீ நாராயண பட்டத்ரி திருவடிகளே சரணம். 64வது தசகம் ஸ்ரீ கோவிந்த பட்டாபிஷேகம். ஆலோக்ய சைலோதரணாதிரூபம் பிரபாவமுச்சைஸ்தவ கோபலோகாः விஸ்வேஸ்வரம் त्वामभिमद्य विश्वे नन्दं भवज्ञादगमन्वभृजन् गर्गोदितो निर्गदितो निजाय वर्गायता तेन तव प्रभावः पूर्वादिगस्त्वय्यनुराग येषाम् ऐदिष्टदावत् बहुमानभारः तथोवमानोदिततत्त्वबोधः सुराधिराजः सह दिव्यगव्या उभेत्य दुष्टावसनष्टगर्भः स्पृष्ट्वा पदाम्बजं मणिमौलिनाधे स्नेहस्नुदैस्त्वां सुरभिपयोभिः गोविन्दनामाङ्गित अभ्यषिञ्चत् ऐरावतो भागृतदिव्यगङ्गा पादोभिरिन्द्रोऽभि च जातहर्षः जगत्त्रयेसे त्वयि गोकुलेसे तथाभिषिक्ते सति गोपवाडः नागेऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रभेदे भवदप्रभावात् कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीदस्तमानेतुमघापुरीं त्वं तां वारुणीं कारणमर्त्यरूपः ससम्भ्रमं तेन जलाधिपेन प्रभूजितस्त्वं प्रतिगृह्य दातम् उभागतस्तत्क्षणमात्मकेहं पिधावतत्तच्चरितं निजेभ्यः हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकनपत्तदृष्णान् निरीश विष्णो परमं पदं तत् दुराभमन्यैस्त्वमधितृसस्दान् स्फुरत्परानन्दरसप्रवाह प्रभुर्न कैवल्यमहाभयोधौ शिरं निमग्ना खलु गोपसङ्गास्त्वयैव भूमन् पुनरुद्धृतास्ते करबदरवदेवं देवगुत्रावधारे निजपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा भवनपुरनिवासिन् पाहि मामाभयेभ्यः। सर्वं कृष्णार्पणं। श्री गुरुवायूरप्पन् तिरुवडिगले शरणम्।